यज्ञोगन्धर्वस्तस्य प्रजापतिर्विश्वकर्मा गन्धर्वस्तस्य ऋषामान्यः गन्धर्वस्तस्यावो भवनस्य वदेयस्य लघुरैर्गायस्फोटकं सुवीर्यकं संवत्सरेणागस्वस्तिं परमेश्चर्यवदनमध्यगन्धर्वस्तस्य विश्वमप्सरसो भवस्सुक्षतिस्वभोदर्भद्रगत्सर्वान् गन्धर्वस्तस्य विद्युतो गन्धर्वस्तस्य प्रजापतिर्गन्धर्वस्तस्य वेदवस्तारिकृमिणराजीवामो गन्धर्वस्तस्याधयो ब्रह्मक्षत्रं वा दुदारिणं ब्रह्मक्षत्रं वा तस्मै स्वाहा स्वाहा भुवनस्य पदेयस्य उपरिहाय सनोरास्वाद्यानिं नाडस्फोटकं लवेजकं संवत्सरेणागस्वस्तिं परमेश्चर्यवदनमध्यगन्धर्वस्तस्य विश्वमप्सरसो भवस्सुक्षतिस्वभोदर्भद्रगत्सर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतमेस्य उपरिगृहाय गुरुब्रह्मणेऽस्मै क्षत्रमयच्छामि नमोऽस्तु सर्वेभ्यो एके च वचनेमनो ये अन्तरिक्षे ये दिविदेभ्यः सर्वेभ्यो नमः ये दौरोजुने यो ये वासोजस्य रश्मिषा येषां सुदृढकृतन्तेभ्यः सर्वेभ्यो नमः यायिषवो यादुतानानान्ये वामनस्पति कुम्भणो देवामने कृतेरदेभ्यः सर्वेभ्यो नमः अयं पुरोहरिकेशः सूर्यरश्मिस्तस्य रजवित्तस्तरसौरास्तेनानिग्रामन्यो पुञ्जकस्थलादकृतस्थलादास्ततो यादुदाना हेति रक्षाग्रहेदनयन् दक्षिणा विश्वकर्मादस्य रथस्वरस्तरथे चित्रस्तसेनानिग्रामन्यो मेनकाचसहजन्यादास्ततो धंक्षरपदवो हेति पौरुषेयो वधग्रहेदनयं पश्चात् विश्वर्यरास्मस्तधर्मोदस्तादमरदत्तसेनानिग्रामन्यो ब्रह्मोदं तेजासरसो दत्ता हेतिर्व्याघ्राप्रेतरजमत्सना सञ्जत्तदस्यस्युते हदित्यरुधेनश्चेनानिग्रामन्यो विश्वानीचकटानीजात्सदरामावो हेतिर्वागप्रेतरजमपरिजनिभाक्पदुस्तस्य नाक्षस्तारिष्टने वित्तसेनानिग्रामन्या विद्मसीजपूर्वदित्यस्त्रासदो विद्युद्धेतरपस्मोऽग्निभ्रेदिस्तेभ्यो नमस्ते नो प्रेतुदेभ्यस्मो यस्तनोद्वेक्षितं भोजं भेदधामि आशुष्यानो वृषभो नरित्मो घनाघनः क्षोभनस्तरिषणीनां संक्रन्दनामि भयेव वीरश्शतगुन्धेनाजगत्साकलिन्द्रः संक्रन्दनेनानि विधेन जिष्णुना इत्यारेण दुष्टवनेन शत्रुणा तदिन्द्रेण ते तदत्सात्मैमिधो नरैर्हस्तेन वृष्णाः श्रीहस्ते सरसङ्गभिर्वदेसङ्गस्रष्टादयित इन्द्रो गणेन प्रकृतिक्षदित्सोमपामासदभ्यो तदन्वा प्रतिहिताभिरस्ताः बृहस्पतिर्वदीयाकथेन रक्षोहामित्रागुमपबाधमानः भर्जन् सेनाः ब्रह्मोदिधादिर्नस्माकमेध्यविदावधाना गोत्रमिदं गोविदं वज्रवाहं जयन्तमत्वप्रवणन्तमोदधा इमं सदा धारणवीरयस्मनिन्द्रगुं सखायो नृगुम्रवध्व परविज्ञानस्तविरक्तवीरस्तहस्मानभाजीतहमानरुद्रः अभिवीरोऽभिदत्त्वादहोजा चैत्रविन्द्रधमानिष्ठगोविदे अभिगोत्राणि सहसागाहमानो राजो वीरस्य तमन्विरिन्द्रः सेनावदुप्रयुत्सो इन्द्रासान्वेता बृहस्पतिर्दक्षिणादित्यग्मणये सोमः देवसेनानामभिमञ्जनीनां जगन्तीनां मरुदोऽयन्तग्ने इन्द्रस्य विष्णो वरुणस्य राज्यादित्यानां वरुणां षड्ढमुग्रं महामनसां भुवनशिवानां घोषो देवानां देवतामुदस्तात् अस्माकमिन्द्रस्तमुजेषुभ्रजे अस्माकं यायिषवस्तादयन्तो अस्माकं वीरावत्तरे भवन् अस्माकं देवावताहवेष उद्धर्यवगरन्नायदान्यत्सत्त्वनां मामकानां महाकुञ्जे उद्धर्यहन् वादिनां वादिनामिन्द्रधानां जयदामे रुघोषः उपप्रेतदेधानस्थिरावस्सन्तु बाहवः इन्द्रावश्यर्म यच्छत्वना दृश्याविदासः अमृतशिखापरावधुधनव्ये ब्रह्मदकुञ्जिता यक्षामित्रान् प्रविधमेषां कञ्चकोच्छिनः अन्वादिदेवत्वनिष्ठादयाभितोमस्ताराजाम्बेनाभिवस्ता गुरोर्वरीयोमरिवस्ते जयन्यन्वामृतदेवाः यत्र बाणाः सम्पदन्ति कुमाराभिषिकारिव इन्द्रो नस्तत्रवृत्रः विश्वाः
मित्रं च मे भयं च मे सुखं च मे सुखिनं च मे सुषा च मे सुधिरं च मे मम ज्ञेवच्चो विहवे स्वस्तु वयं वेन्धानास्तनुमं पुषेम पर्यन्नमन्तां प्रतिहस्तरस्रस्तराध्यक्षेण मुदनादेव मम देवादिहवे सन्ततभैर्वावन्तो मरुतो विष्णुरग्निः मम अन्तरिक्षमुदोपस्मह्यं पादपवदार्गामे अस्मिन् मयि देवादिविरमायन्तां मय्याशीरस्तु मयि देवहूतिः दैव्याहोदारावनिषं तपोर्वेरिष्टास्यामधनुवासुवीराः भक्ष्यैर्यजन्तुमजानि हव्यागोरिः सत्यामनसो मे अस्तु ये रोमाणिकान्तरवञ्चराहं निःश्रे देवासो अधिमोदनामे विश्वे देवासैकवीरयध्वम् आहास्महे प्रजयामातनोभिर्मादधानत्विषये सोमराजन् अग्निर्मन्युं प्रतिविदन् पुरस्तादुदग्धो गोपाः परिवाहिनस्त्वम् प्रत्यञ्जोजन्तविगतः पुनस्ते मीषान् चित्तं प्रबुधाविनेशते धाताधातृणां भुवनस्य यत्पदर्देवगोसविदारमभिमातिकाहम् इमं यज्ञमस्मिनो भागहस्पतिर्देवाः पान् विदमानन्यकाले रव्यजानो मेघशर्मयगोसरस्मिनहरे पुरोहतपुरक्षो सः प्रजाये हरे सुमृढे नमरोरेषो मामलादाः येन समत्ता वदेहो वन्दिन्द्राज्ञभ्यावो बाधामहेतान् वसवो रुद्रादित्या उपरिस्पृहम् ओग्रञ्जेत्तानमतिराजमक्रन् अर्वाञ्चमिन्द्रमदोहामहे योगो युद्धरजनस्वनित्रः मर्मो यज्ञं विहवेजुरस्वास्य कुर्मो हरिवो मेजिरन्तान् अग्ने परमे प्रथमस्य प्रतेजसो ब्रह्माजन्यं भवस्य इन्द्रे विश्वस्यां विषिप्रविजां समेमहे सदावञ्चर्तकुम्भदः यस्येदं प्राणन्यविहत्यते देवस्य जातं जनमानं च केवलं तं यज्ञनाथिजो हमे विहरावञ्चर्तकुम्भदः इन्द्रस्य मन्ये प्रथमस्य प्रतेजसो वृत्रग्रस्तो मा उपाकः यो जातकस्य गताः भवमगन्धाधरावञ्चर्तकुम्भदः यस्यङ्ग्रहमन्यनितं प्रधेयधेयः पुष्टानि सकन्दते क्रीडानि स्तौमेन्द्रन्नाधिजो हमे विहरावञ्चर्तकुम्भदः तमेवां मित्रावरणादस्य मित्रकुम्भदोसारकं हनायन्द्रेभे यादादारकं धरधै यादवग्रादानो मुक्तधमागतः यो आग्रहजरिजरश्मिस्तरन्मामितस्तरन्तमभयादिदोषकेन्द्र लोम विग्रावरणानाधिरोजो हमे मितौनो मुक्तधमागतः आजोस्य विदरविदधानि मन्दहे यावात् मन्मद्विभलोय मदनक्षरः यौ विश्वस्य परिभो भवदस्तौनो मुक्तधमागतः उमश्रेष्ठानाजिरो देवजो धर्मे अस्तिरन् सोमि भाजकुं सवितारन्नाजिरोजो हमे मितौनो मुक्तधमागतः अथेन नोरथेनामक्रोदयेन भण्डविष्टौ दृढमेभिरश्रैः जयो देवो देवे कृष्णोरस्तौनो मुक्तधमागतः यदगानं महदकं सोऽविराजात्रिदग्नेन धकुंसलमिच्छमानो स्तौमि देवावश्विनो नाजिरोजो हमे मितौनो मुक्तधमागतः अनजान् मन्वेधिरो प्रबन्धप्रेमां वाजं विश्रामवन्तु विश्वे आशो रूपे श्रीमानोदयेनो मुञ्चन्वेदः इत्तमाजकं वेदितकं सहस्रदिव्यकं दग्धप्रदादृष्टा स्तौमि देवान् मरुतो नाजिरोजो हमे मितैनो मुञ्चन्वेदः देवानां मन्वेधिरो प्रबन्धप्रेमां वाजं विश्रामवन्तु विश्वे आशो रूपे श्रीमानोदयेनो मुञ्चन्वेदः विरोधि पौरुषेण दैवेन स्तौमि विश्वान् देवान् नाजिरोजो हमे मितेनो मुञ्चन्वेदः अननाज्ञानिपतिरन्विदजमदे त्वं वै नरो पृष्ठो दिवे हे अप्रदेधामविरोजोभिर्ये प्रतिष्ठे भवनामदूना स्तौमि विजावा पृथिवे नाजिरोजो हमे मितेनो मुञ्चनमगुंहसः पूर्वे रोदसे परिभक्तो दक्षेत्रस्य वन्येभिरो ब्रूयात् स्तौमित्यावा पृथिवे नाजिरोजो हमे मितेनो मुञ्चनमगुंहसः यत्ते वयं पुरुषत्रादविष्टाविद्वागुं तस्य घृमागच्छनागः गृहे स्वस्माकं मदितेरणागाभ्येनागं शिशिश्रभो विश्वशग्ने ध्यानत्पदवो गौरियन्ति प्रतिहृदाममुदराणि दत्ताः एवात्ममस्मत्नमुद्रात्यकं भ्रातार्यज्ञे मुदरान्नायः समेचेनामादिप्राजेरिक्तस्यास्ते किरधिपतिरधिवारक्षितायष्टाधिपतिरियश्च गोप्तादाभ्यां नमस्तौ विष्मायश्च नाभ्येक्षितं
Thank you.
सदा अठन्ते मनसस्थितेन भूतं भाग्यं जगुप्यते तद्विदेवेश्वद्विजम् आदरेत पुरस्सरं हरेरेरिमकुंहवम् मनश्रेयसि श्रेयसे कर्मणि यज्ञमतिं ददन विशदामेवायुधकुंहवे विराट्येति पुरोहिता अभ्यवादनकालिने दयारूपाणि बहुधा वदन्ते एतां देवा परमे दरिद्रे सारो विराटनवस्फुरन्ति वाग्देवी जगदामिदकुंहवे चक्षुर्देवानां ज्योतिर्भेद्यक्तम् अस्य विज्ञानाय बहुधा निधीयते अस्य नमसीमहे मारोहासेन्द्रक्षणम् आदिर्णः प्रतीयता अनन्ताश्चक्षुषा वयं जीवाज्योतिर्षीमहे सुभज्योतिर्दामकम् श्लोकेण भद्रभुजनं वन्द्य सत्यं श्लोकेण वाचं बहुधोद्यवाना श्लोकेण मोदस्य महस्तश्रूयते श्लोकेण सर्वाधिराधनोमि येन प्राच्य उददक्षिणा शृण्वन्त्यत्तरान् प्रतिश्रोत्रं बहुधोद्यमानम् अरान्वेविस्परिसर्वं बभूव कुण्ठे व्याघ्रौदयापदागो निरक्तो ब्राह्मणे दूषेया ईश्वर्या देवी सुभगा विदार साना कण्वच्चरारुद्धिराणा या दुवामाजराजा अश्वस्यक्रं ये वरुणस्य मायो तीव्रय्या देवी सुभगा विदार साना कण्वच्चरारुद्धिराणा हिरण्ये हिरण्येषु पुरुषेषु घोषो इन्द्रिया देवी सुभरास्ताना साना कण्वक्षुरावं विधाना नयक्षेषुरहस्वादे पादे भजने वरुणसुषुप्मे इन्द्रिया देवी सुभगादिदाना साना कण्वक्षुरावं विधाना राणसि विराटसि सम्राटसि सुराटसि इन्द्रायत्वा तेजस्व तेजस्वं दर्गश्रीणामि इन्द्रायत्वोजस्वदवोजस्वं दर्गश्रीणामि इन्द्रायत्वावयस्वदेवयस्वं दर्गश्रीणामि इन्द्रायत्वायुष्मदायुष्मं दर्गश्रीणामि तेजोऽसि अर्दन्ते प्रयच्छामि तेजस्वदस्तमे मुखं तेजस्वच्छिरास्तु मे तेजस्वादविश्वदः प्रत्यङ्ग तेजसा संविदुःखिना तेजोऽसि अर्दन्ते प्रयच्छामि तेजस्वदस्तु मे मुखं तेजस्वच्छिरास्तु मे विश्वदः प्रत्यङ्ग ज्योतिषा विभुः Hare
यदवर्यन्नस्मि अहं सर्वशो भवामि तदा विद्याभिर्वेदवन्ति देवीं राजभजनजोडयन्वाग्वदन्ति अनन्तानन्तादजनिर्मिदाम्भिः देवादसम्भोजनानि एकाक्षरादिपदाभूषप्रदान्ता देवा उपजीवन्ति विश्वे देवा उपजीवन्ति विश्वे आजङ्गन् सर्वा प्रसवो मनुष्याः आजीवा विश्वाभुवनान्यर्पिता सानोहमञ्जगदामिन्द्रवर्ती वागश्वरं पृथुविराजस्य वेदानां मातापदस्य नोभिः अवन्ति देवी धर्मामेनस्तु विश्वविदा उपादिमः सूर्या उपानन्दवसा विचक्षणा विश्ववारा परिभोभावरेण्या मानवपदं मदिमन्दामहि प्रदा विश्वपरे प्रतरणादनन्दा सुवर्विदा दिशते बोधिरश्मी वसत्ते सदर्शना मनस्विनो मानजगदोडिमन्दिरम् श्रवो नद्यः सप्तविप्रदे द्यावाक्षामा पृथिवीतरिशतं वपः अस्मै सूर्यादन्प्रभदा विचक्षे सत्येकमिन्द्रजलदो विचर्वरं पूर्वापरन्तरदो माधुरीतो सुशोक्रीडन्तो परिदातो अभ्रनं विश्वा
भवना विदष्टे तोरिण्यो विदज्जायते पुनः रण्यवर्णा सुजयमाराजा राजा आसां देवास्येवाणक्षुरारस्यदा आवोधत्रादिस्यामि नासदासि नोसदासि तदानि नासि तदोनो व्योमावरोजते इमावरी वक्वारसिद्धन्मन्ने भक्तिमासे ज्ञानं कबीरं भगवद्विरमतन्तरेहिणा रात्र्यान्नामे दुर्गेतः आनीतपादग्रस्वयाविवेकम् अस्माद्धान्यन्नहरकिञ्चनसा नमासि प्रभुगूढमग्रे प्रवेशं सदिरङ्गसर्वमायुधं हुसेन उपवेदयदासीत् कामस्तग्रेकसमनन्दोहि मधुरेण प्रथमिदासीत् कवयो वनीता यस्मिनो दवरस्मिनेका अदस्मिदासी सुमयस्मिदासी वेदो धामासन्महिमानासन्न भावस्तारयते परस्ताद कोधारयते विरोधोदे पुराजादामुदयमनुसृति भगवान्देवास्यमृत्युनाद अथा गोमेदगतमा भूवा यस्य भान्तिरश्मयो यस्य केतवः यस्येवा विश्वाभुवनानि सर्वाः सकृत्तिकाभिरभिसम्पदानः अग्निर्नो देवस्तुतिते दधातु प्रजापते रोहिणी हेतुपत्नी विश्वरूपाकरति चित्रभागः सारो यज्ञस्य स्तुतिते दधातु यथा जीवेन सुरसवीराः रोहिणी देवजगात्पुरस्ताद् विश्वारूपाणि प्रतिमोदमाना प्रजापतिर्विजावर्धयन्ति प्रिया देवानां प्रजातियज्ञं सोमो राजा हृगतीर्षेणागन् शिवन्नक्षत्रं प्रियमस्ति भाव आप्यायमाना बहुध वेदं प्रजायजमाने धातु इदके नक्षत्रं नरीरमस्ति तस्मै देवो सन्नयेधित्पदे सञ्जदष्पदे आत्मया रुद्रप्रथमानयेति श्रेष्ठो देवानां प्रतिरग्निनाः नक्षत्रमस्य अभिजा देव मानवजामुदेर्षम्मोदवीरान् हेति रुद्रस्य वर्णवर्णक्तो आत्मा नक्षत्रं विरजात् भगन्नः श्रेष्ठो देवानां प्रणादुष्टो
शिष्य पुरस्तादुतमध्यतो नः बृहत्तरणः परिपादो बाधेन अन्ते नोभयन्नदां वीर्यस्य पदयस्याम सर्वेभ्यो विरस्दुष्टम् आश्रयाय रामयन्दिदेकः वे अन्तरिक्षं दिवि क्षेन्दे आयात देवस्य विदोपयातो हिरण्येन सुविदार्थेन वनस्तवं सुभगं विद्वलापदम् प्रयच्छन्तं पपरिं पुण्यमच्च हस्तः प्रयच्छत्वं मदीयः दक्षिणेन प्रतिगुभ्रीमयेन जातारमध्यविदाविदेय यो हस्ताय प्रसवादि यज्ञं तत्नक्षत्रमभ्येचित्रा सुभगं सदैवनिकोदमाना सकलेनवदान्मत्यागश्च रूपाणि विकंसन्वनानि विश्वा नक्षत्रं भूरिराश्रमह्यं तन्नः प्रजां वीरवदेकं सनोदो भूभिर्नाश्रये समनक्तियज्ञं वायं नक्षत्रमभ्येदृष्ट्या त्रिष्मजं गोविरभौरोर्वाणः नक्षत्रं भूरिराश्रमह्यं यथा तदेव दुरितानि विश्वा भूरमस्मच्छत्रवो इन्द्रभीताः चन्द्राग्ने कृतधानदर्शामे नादेवानुमदन्तु यज्ञं पश्चात्प्रस्थानमयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपो विडोषस्तत्रोरमहासमानो पवक्त्रन्वदतामरादिम् पूर्णामस्यादुतपूर्णापुरस्तादे पूर्णमासीदिकाय तस्यां देवानि सम्पदन्तः उत्तमेन यजमानयन्तः पृथ्वी समर्चाय परिसरोगाः ॐ नमः स्थितकाक्षोभमानाः आप्यायन्ति युलितानि विश्वाः यजमानाय यज्ञं दध्यात्माव्यय नमो भदत्य निमित्तं देवं मित्रधेर्नास्तु मनोराजानविडा वर्धयन्तः तदेव शरदः समीराः शिवं